आप्यायस्ततमेतदे विश्वतस्वामर्षियम् भवावाचस्तदङ्गते यदि क्षेरेण अस्नावयामि यदि क्रापण्णोकारिषं जिष्णो मदद्वारणम् यदि तद्दास्नावयामि शुक्रमति ज्योतिरसि ब्रह्मरसि यदि आज्येन अस्नावयामि मधुवातारुकायतमदक्षन्दसिन्धवः माध्येगावो वन्दुनः मधुनास्नावयामि स्वादुः स्वादुमुत्तादं शक्कलेन अस्नावयामि ओम यापलनीजयाशपुष्णी फलोदकेन स्नापयामि पंचामृत स्नानादं शुद्धादक स्नानं समर्पयामि अभिवस्त्रावस्त्रम् ओम मोटंगा गाते दिखदा अटंगा ओम यापलनीजयाशपुष्णी फलोदकेन स्नापयामि पंचामृत स्नानानन्तरं शुद्धादक स्नानं समर्पयामि ओम आपका ओम स्वादिष्टाय पवस्वसमदाराय इंद्राय पादावे सुतः रक्षोः विश्वदर्शने रवयो निमयो हतम् गुणाः सदस्तवासादतो परिबोधानामो भवं विष्णोरुत्रहन्तामः परिश्रादो मघोणाम् अभ्यर्षमहानां देवानां बीजमन्दाराम् अभिवाजामतस्तवाः स्वामच्चाचरामसुतरत्नं दिवे दिवे इन्दोर्वेण अर्थाः पुरादिजयपरिष्कृतमोमन्दोरस्तद्विदा वारेण शश्वदातना तमेमन्वी समन्यः कृप्नन्ति योजानोदजा तदारप्पार्येदिवे तमेमन्तिग्रिवोदं दिवाकृणुतमिं तदातु वारणं मधुं सोमिन्द्राय पातावे अस्तेदिन्द्रोमलेश्वा विश्वा रुद्राणि जिज्ञते शूरो मगाजामम्मते पवस्वदेव वीरति पवित्रं सोमरम्या इन्द्रविन्दो रुषावीशा आवश्चत्वमहेश्वर ऋषेन्द्रो जुन्नवत्तमः आयोनिं दर्नशिष्यादः अदक्षतप्रियमधुदारा सदस्या वेदसाः अपवशिष्टदक्रतोः महान्तन्त्वमहीरन्नाभोर्षन्दसिन्दावः यद्गाभिर्वासयित्सते समुद्र अप्तुमामृजविष्ठम्भो तरुणो दिवः सोमपवित्रे अस्मयोः अचक्षदृशा हरिर्महान् मित्रोणदर्शदः संसूरेण रोचते गिरस्त इन्दभोजासान्मुज्यन्ते पश्चिमाः या बिर्मदाय चम्बासे त्वं त्वामदाय कृष्वाय बलोककृर्तमीमहे तव प्रशस्तयोर्महे अस्मभ्यामिन्दुमिन्दुयो मध्यपौस्तधाराय प्रजन्योर्वृष्टिमाञ्जीवा गोषा इन्दोर्षस्तुस्तदा भाषदाबुधा आत्मा जज्ञस्य पूर्व्यः एष देवो अमर्तपर्णवीरेव दीयते अभिद्रोणान्नाशुतम् एष देवो विपाकृतो त्रिपुरां सुधावते पवमानो अदाभ्यः एष देवो विपुण्यवत्पवमानो ऋताजभिः हरिर्वाजाय मृज्यते एष विश्वादिवक्तनम् एष दिवं व्याधारत्तिरोषदान्तस्रोदः पवमानसद्वरः एष प्रत्ययेन जन्माना देवो देवेभ्यस्ततः हरिपवित्रे अर्षति एष उत्सवो जिज्ञानो जनयन्दिशाः दारायापवते ततः सनाच सोमजेशी च ॐ शान्तिः शान्तिः शान्तिः।